జై శ్రీరామ్. శ్రీ రామపీఠం రామచంద్రపురం శ్రీ రామపీఠం వారి ఆధ్వర్యంలో కుక్కండ సత్యవతి గారు లక్షవర్తి వ్రత మహోత్సవం శ్రీ రామపీఠం వారి ఆధ్వర్యంలో జరిపించడం జరిగింది. వారి కుమారులు కొక్కొండ వీరభద్ర సుబ్రహ్మణ్య శాస్త్రి గారు, వారి శ్రీమతి సాయి లక్ష్మీ మాధురి గారు, వారి రెండో అబ్బాయి కొక్కొండ స్వామి గారు ఈ యొక్క వారి అమ్మగారి చేత విశేషంగా లక్షవతి వ్రతాన్ని శ్రీ రామపీఠం వారి ఆధ్వర్యంలో జరిపించడం జరిగింది. ఎవరైనా లక్షవతి వ్రతాలు కానీ ఏదైనా పూజలున్నా యాగాలున్నా ప్రతిష్టలున్నా మా పీఠాన్ని సంప్రదించండి. శ్రీ రామపీఠం తరపున జరిపించడం జరుగుతుంది. జై శ్రీరామ్, జై శ్రీరామ్. స్క్రీన్ మీద మా నెంబర్ ఉంది, సంప్రదించే వారందరూ కూడా సంప్రదించండి. జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. అతో దేవా ఆవంతు నో యతో విష్ణుర్విచక్రమే పృథివ్యాः సప్తధామాభిः ఇదం విష్ణుర్విచక్రమే త్రేధా నిదాధే పదం సమూఢమస్య పాంసురే त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्मानि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुरातातं तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमं पदं विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजांसि यो अस्काभायदुत्तारं सधस्तं विचक्रमाणस्त्रेधोरुगायः प्रतद्विष्णुस्तपते वीर्येण मृगो न भीमः कोचरो गिरिष्ठाः यस्योरिषु त्रिषु विक्रमाणेष्वधिक्षियन्ति भुवनानि विश्वा प्रविष्णावेशूषवे तुमन्मा गिरिक्षिता उरुगायाय वृष्णे य इदं दीर्घं प्रयातं सधस्थमेको विममे त्रिभिरत्पदेभिः यस्य त्रिपूर्णामधूना पदान्यक्षीयमाणा स्वधया मदन्ति य उत्त्रिधातु पृथिवीमुदद्यामेको दाधारभुवनानि विश्वा तदस्य प्रियमभिपातो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य सैबन्धोरित्था विष्णोः पदे पारमे मध्व उत्साह तावां वास्तोऽन्यस्मसि गमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राह तदोरुगायस्य वृष्णः परमं पदमवाभाति भूरि प्रवः पान्तमन्धासो धियायते महेशूराय विष्णावे चार्चत यासानो निपर्वतानामदाभ्यामहस्तस्थदुरर्वादेव साधुना त्वेषमित्था समरानं शिशीवतोरिन्द्रा विष्णो सुतपावामुरुष्यति यामर्त्याय प्रतिधीयमानमित्कृशानोरस्तोरशनामोरुष्यथाः ता ईं वर्धन्ति नह्यस्य पोंस्यन्न मातरा नयसि रेतासे भुजे दधाति पुत्रो वारं परं पितुर्नाम तृतीयमधीरोचने दिवः तत्तदिदस्य पोंस्यं गृणीमसीनस्य त्रातुरा मृगस्यामील्हुषाः यः पार्थिवानि त्रिभिरद्विगामभिरुक्रमष्टोरुगायाय जीवसे द्वे इदस्य क्रमाणे स्वर्दृशोऽभिख्याय मर्त्यो भुरण्यति तृतीयामस्य न किरादादर्शनवयश्च न पतयन्तः पतत्रिणाः चतुर्भिः साकन्नावतिं च नामाभिश्चक्रन्न वृत्तं व्यतीङ्ग्रवीवत्। बृहच्छारीरो विममानरुक्वाभिर्युवा कुमारः प्रत्येत्याहवम् पवा मित्रो न शेव्यो घृतासु तिर्विभूर्युम्न एव या सप्रथाः। अथा ते विष्णो विदुषा चिदध्यस्तोमो यज्ञश्चराध्यो हविष्माता। यः पूर्व्याया वेधसे न वीयसे सुमज्जानये विष्णावेददाशति। यो जातमस्य महतो महिब्रवस्ये दुःश्रवोऽभिर्युज्यम् चिदभ्यासतु। तमस्तोतारः पूर्व्यं यथा विदरुतस्य गर्भम् जनुषा पिवर्तना। आस्या जानन्तो नाम चिद्विवर्तनमहस्ते विष्णो सुमतिं भाजामहे। तमस्य राजा वरुणस्तमश्विना क्रतुं सचन्तमारोदस्य वेधसाः। दाधारदक्षामुत्तममाहर्विदम् व्रजम् च विष्णुः सखीवाम् अपोर्नुते। आयो विवाया सचथा आय देव्य इन्द्राय विष्णुः सुकृते सुकृत्तारः। वेधा आजिन्वत्रिशतस्त आर्यामृतस्य भागे यजामानमाभाजतु। सम्भाम् कर्माणा समिषाही नोमीन्द्रा विष्णो अपराजस्पारे अस्या। जुषेधा यज्ञन्द्रवीणम् च धत्तमरिष्टैर्नः पतिभिः पारयन्ता। या विश्वासाञ्जनितारा आमतीनामिन्द्रा विष्णो कलशा सोमधाना। प्रवाङ्गिरः सस्यमाना अवन्तु प्रस्तोमासो गीयमानासो अर्कैः। इन्द्रा विष्णो मदपति मदानामा सोमय्या चन्द्रवीणो दधाना। संवामञ्जन्त्वक्तुभिर्मतीनां संस्तोमासः सस्यमानास उक्थैः। आवामश्वासो अभिमादिशाः इन्द्रा विष्णो सधमादो वहन्तु। जुषेधां विश्वाहवानामतीनामुपब्रह्माणि शृणुतं गिरो मे। इन्द्रा विष्णो तत्पानयाय्यं वां सोमस्य मदा पुरुचक्रमाथे। अग्रोणतमन्तरिक्षं वरीयो प्राथतं जीवसे नो रजांसि। इन्द्रा विष्णो हविषा वावृधानाग्राद्वाना नमासारातहव्या। घृतासुते द्रवीणं धत्तमस्मे सामुद्रस्थः कलशः सोमधानाः। इन्द्रा विष्णो पिबातं मध्वो अस्य सोमस्य दस्राजठरं वृणेथा। आवामन्धांसि मधिराण्यमन्नपब्रह्माणि शृणुतं हवं मे। उभाजिज्ञुथन्न पराजयेथेन पराजिज्ञे कतरश्च नैनोः। इन्द्रश्च विष्णो यदवस्पृधेतान् त्रेधा सहस्रं विदधैरयेथाम्। फलो मात्राया तन्वा वृधाननते महित्वमन्वश्नुवन्ति। उभे ते विद्मरजासि पृथिव्या विष्णो देवत्वं पारमस्या वित्से। न ते विष्णो जायामानो न जातो देवा महिन्मः परमन्तामाप। उदस्तभ्राणाकामृष्वं बृहन्तं दादर्थप्राचीं ककुभं पृथिव्याः। इरावती धेनुमतीः भूतं सूयवसिनी मनोजेतसस्य। व्यस्तभ्ना रोदासी विष्णवेते दादर्था पृथिवीमभितो मयूखैः। उरै यज्ञाया चक्रधरुलोकं जनयन्ता सूर्यामुषासामग्निम्। दासस्य चित्पृथिप्रस्य माया जग्नथन्नरापृथनाज्येषु। इन्द्रा विष्णो दृंहिताः सम्भारस्य नवपुरो नवतिञ्च स्निरिष्टम्।